अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी मन की बात इत्येतस्य कार्यक्रमस्य माध्यमेन देशवासिभिः समं निजविचारान् संविभाजयेत्। एषः आकाशवाण्याः मासिक कार्यक्रमस्य 23+100तमः अस्ति भागः। दूरदर्शन आकाशवाण्याः च सर्वाभ्यः वाहिनीभ्यः भवेत् एतस्य कार्यक्रमस्य सजीव प्रसारणम्। पाकिस्तान देशस्य वजीरिस्तान नगरे दुरापादितम् आक्रमणम् आलक्ष्य पाकिस्तानेन प्रकाशितम् आरोपपरं वक्तव्यं भारतेन सर्वथा निराकृतम्। भारतीय विदेश मन्त्रालयेन प्रकाशितं वक्तव्यम्। कोलकाता स्थितस्य लॉ कॉलेज इत्येतस्य छात्रया समं जाते दुष्कर्म प्रकरणे भाजपा दलस्य विरोध प्रदर्शनं प्रवर्तमानम्। आरक्षिभिः रात्रौ दुष्कर्म प्रकरण जातं पुनः चित्रांकितं। पीडितायाः वक्तव्यं तावत् सुरक्षितम्। संयुक्त राज्य अमेरिका देशेन IAEA इत्येतस्य महानिदेशकस्य ग्रॉसी इत्येतस्य निग्रहण मृत्युदण्डयोः ईरान देशस्य अभियाचना निराकृता। संयुक्त राज्य अमेरिका देशस्य विदेशमन्त्री मार्को रूबियो इत्येषः कथितवान् संयुक्त राज्य अमेरिका IAEA इत्येतस्य करोति समर्थनम्। क्रीडावार्तायाम् इंग्लैंड देशस्य यात्रायां भारतीय महिला क्रिकेट दलं जयेन समारब्धवत् प्रतियोगिताम्। श्रृंखलायाः प्रथमे 20-20 इत्याख्ये द्वन्द्वे इंग्लैंड दलं 97 धावनाङ्कैः पराजितम्। दलस्य नायिका स्मृति मन्धाना इत्येषा शतकीयां पालीं खेलितवती। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः 11 वादने मन की बात इत्येतस्य कार्यक्रमस्य माध्यमेन देशवासिभिः समं निजविचारान् संविभाजयेत्। अद्य तावत् आकाशवाण्याः मासिक कार्यक्रमस्य 23+100तमः भागः प्रसारितः भवेत्। कार्यक्रमः एषः आकाशवाणी दूरदर्शनयोः समस्तकेन्द्रेभ्यः अन्तर्जालफलकेभ्यः दूरभाषीयतन्त्रांशेन च प्रसारितः स्यात्। हिन्द्यां प्रसारणात् परम् एतस्य कार्यक्रमस्य क्षेत्रीयभाषासु अपि प्रसारणं यथासमयं जायेत। अवधेयं यत् कार्यक्रमस्य एतस्य प्रसारणं प्रतिमासम् अन्तिमे रविवासरे भवति। प्रधानमन्त्री नरेन्द्र मोदी अन्ताराष्ट्रियान्तरिक्षस्थात्रे उपस्थितः शुभांशु शुक्लेन समं संवादं कृतवान्। प्रधानमन्त्रिणा सह साधिते संवादावधौ असौ स्वीय अनुभवान् संविभाजितवान्। तदनु प्रधानमन्त्री तस्मै शुभकामनाः प्रदत्तवान्। अथ तस्य अन्तरिक्षयात्रां भारतीयान्तरिक्षविज्ञानस्य भविष्याय महत्वपूर्णां कथितवान् इति। प्रधानमन्त्री नरेन्द्र मोदी आचार्य विद्यानन्द महाराजवर्यस्य जन्मशताब्दी महोत्सवस्य शुभारम्भं कृतवान्। अत्र अवसरे प्रधानमन्त्री स्मृति प्रैषचिटिकायाः स्मारकमुद्रायाः अथ आचार्यवर्यस्य जीवनाधारितस्य पुस्तकस्य विमोचनमपि कृतवान्। अस्मिन् महोत्सवे प्रधानमन्त्रिणे नरेन्द्र मोदी इत्येतस्मै धर्मचक्रवर्ती उपाधिः प्रदत्तं गतः। अनेन हि सहैव राष्ट्रसेवायाः अथ समृद्ध सांस्कृतिकरिक्थस्य संवर्धनदिशि प्रधानमन्त्रिणः योगदानं विशिष्टतया उल्लिखितं जातम्। इस अवसर पर आपने मुझे धर्म चक्रवर्ती की उपाधि देने का जो निर्णय लिया है, मैं खुद को इसके योग्य नहीं समझता। लेकिन हमारा संस्कार है कि हमें संतों से जो कुछ मिलता है उसे प्रसाद समझकर स्वीकार किया जाता है, और इसलिए मैं आपके इस प्रसाद को विनम्रतापूर्वक स्वीकार करता हूं और मां भारती के चरणों में समर्पित करता हूं।
गृहमन्त्री अमितशाहः अद्य निजामाबाद स्थले राष्ट्रीय हल्दी बोर्ड इत्येतस्य मण्डलस्य मुख्यालयम् उद्घाटयेत्। तावत् असौ कृषकमहासम्मेलनमपि तत्र सम्बोधयेत्। केन्द्रीय गृह सहकारिता मन्त्री अमितशाहः गतदिने गुजरात राज्ये अनेकासां विकासपरियोजनानां शिलान्यासम् उद्घाटनं च कृतवान्। अत्र क्रमे सर्वादौ गृहमन्त्री अमितशाहः गोध्रास्थले स्थिते श्री गोविन्दगुरु विश्वविद्यालये विभिन्नानां परियोजनानां दृश्यश्रव्यप्रणालिकया शिलान्यासम् उद्घाटनं च कृतवान्। पाकिस्तानस्य वजीरिस्ताननगरे दुरापादितम् आक्रमणम् आलक्ष्य पाकिस्तानेन भारतम् आरोपपरं वक्तव्यं प्रकाशितम्। तावत् एषः आरोपः भारतीयविदेशमन्त्रालयेन सर्वथा निराकृतम्। अवधेयं यत् पाकिस्तानदेशस्य खैबर पख्तूनख्वा स्थलस्य उत्तरवर्ती वजीरिस्तान जनपदे आत्मघात्याक्रमणं सञ्जातम्। आक्रमणकारी पाकिस्तानसेनामालक्ष्य तथैव आक्रमणं कृतं यथा कश्मीरस्य पुलवामा स्थले सञ्जातम् आसीत्। कोलकाता स्थितस्य लॉ कॉलेज इत्येतस्य छात्रया समं जाते दुष्कर्म प्रकरणे भाजपा इत्येतत् दलं विरोधप्रदर्शनं समाचरति। तावत् रात्रौ आरक्षिभिः दुष्कर्म प्रकरणजातं पुनः चित्राङ्कितम्। एतदनु पीडितायाः वक्तव्यमपि सुरक्षितं गतम्। नेपालदेशस्य काठमाण्डुनगरे 19 विश्वसंस्कृतसम्मेलनं समायोज्यमानमस्ति, यस्य मुख्यायोजकः अस्ति प्रोफेसर काशीनाथ न्यौपानेवर्यः। कथं किं च विशिष्टम् अत्र सम्मेलने समायोज्यमानम् इति ज्ञातुम् आचार्यवर्येण समं संवादं साधितवान् अस्माकं वार्ताहरः डॉक्टर नारायणदत्तमिश्रः। अवलोकयन्तु। 19 विश्वसंस्कृतसम्मेलनस्य समायोजकेषु ये तावत् मुख्यास्पदत्वं भजन्ते तेषु अस्ति कश्चित् विशिष्टः आचार्यः प्रोफेसर काशीनाथ न्यौपानेवर्यः। तेनैव सह संवादं साधयामः। अथ तत्र महोदय स्वागतमस्ति। अहं ज्ञातुकामः यत् वस्तुतः अत्र कति नाम वैदेशिकाः प्रतिभागिनः अथवा सम्पूर्णतः साकल्येन वा तत्र कति प्रतिभागिनः सन्ति एतस्मिन् संस्कृतसम्मेलने अत्र उपस्थिताः? वस्तुतः ह्यः उद्घाटनकार्यक्रमे 1800 जनाः प्रतिभागिनः आसन्। अत्र पत्रवाचकरूपेण पत्राणि अनुसन्धानपत्राणि लिखित्वा आगतानां संख्या प्रायः 1000 वर्तते। भारतात्, नेपालात्, चीनदेशात् आधृत्य 500 जनाः सन्ति। तदतिरिच्य वैदेशिकानां नाम यूरोप, अमेरिका, ऑस्ट्रेलिया, जापान आदि देशेभ्यः समागतानां विदुषां संख्या प्रायः 500 विद्यते। प्रायः 1200 जना तु पूर्णरूपेण प्रतिभागिनः सन्ति इदानीं। तत्र विशिष्टानि सत्राणि अपि अत्र नाम भवेयुः। तानि कानि? विशिष्टानि अनेकानि सत्राणि सन्ति। यथा एकं डिजिटल वर्ल्ड इदानीं प्रचलति, तदर्थं कम्प्यूटेशनल संस्कृत अस्ति। तत्र AI अपि अस्ति। कथं कृत्रिमी बौद्धिकता कथं प्रचलति एतत् सर्वमपि अत्र चिन्त्यते संस्कृतज्ञैः। जटिलरोगाणाम् आयुर्वेददृशा चिन्तयितुमपि सत्राणि आयोज्यन्ते, विशिष्टसत्राणि। अथर्ववेदे भैषज्यविज्ञानं किम् अस्ति, कृषिविज्ञानं किम् अस्ति तदपि चिन्त्यते। एवं च विशेषतया इदानीं महिलानाम् एव वाक्यार्थसभा अपि अस्माभिः समायोजिता। तत्र बालिकाः, युवत्यः, अन्याश्च प्रौढाः विदुष्यः समागताः सन्ति। एवं रीत्या अहं तु चिन्तयामि समग्रस्यापि संस्कृतजगतः संस्कृतविषयाणां वा एकत्रैव उपस्थापनम् अत्र विधीयमानं वर्तते। एकस्मिन् दिने कति सत्राणि आयोज्यन्ते नाम शोधपत्रवाचनदृष्ट्या? प्रायः 20 कक्षाः नाम सत्राणि सन्ति एककालं। चतुर्वारं गृहीत्वा 80 पुनः अतिरिक्तानि अपि सन्ति। सर्वम् आधृत्य प्रतिदिनं प्रायशः 100 सत्राणि भवन्ति। 3 दिनेषु 300 सत्राणि अस्माकं भविष्यन्ति। वस्तुतः महोदयेन विज्ञापितं यत् कथमिव तत्र सहस्राधिकप्रतिभागिनः अत्र विश्वसंस्कृतसम्मेलने अत्र सम्मिलिताः सन्ति। संस्कृतश्रियः संवर्धनम् अत्र ते कुर्वन्तः सन्ति। मन्ये विश्वसंस्कृतसम्मेलनस्य साफल्यम् एतदेव। सकले अपि संसारे संस्कृतस्य नाम या गतिः वर्तमानकालिकी अस्ति सा इतोपि नाम तत्र सुदीर्घा स्यात्, सुविस्तृता स्यात्। तावत् अहं दृश्यांकनकारेण नवीनकुमारेण सह नारायणदत्तमिश्रः, DD न्यूज़, काठमाण्डु नगरतः।
प्रियाः वीक्षकाः, संस्कृतसंवलितस्य साप्ताहिकस्य वार्तावलीति कार्यक्रमस्य पुनः प्रसारणं भवन्तः अद्य प्रातः 7:30 द्रष्टुं शक्नुवन्ति। दाददीता विचारयन् संस्कृतं न कस्यापि प्रदेशस्य भाषा, समग्रस्य विश्वस्यैव भाषा इति अधुना वयं पश्यामः। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्। मन की बात है जन जन की। संघर्ष